संकटनाशन गणेशस्तोत्रम्। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यमायुष्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तदाष्टकं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसंयम्य पठे नरः न स विघ्नभयं तत्र सर्वसिद्धिकरं परं विद्यादि लभते विद्यां धनादि लभते धनं पुत्रादि लभते पुत्रान् मोक्षादि लभते गतिं जपेत् गणपतिस्तोत्रं षड्मिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशया अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्री नारदपुराणे संकटनाशनं नाम गणेशस्तोत्रं सम्पूर्णम्। गणपति बप्पा मोरिया। गणेश महाराज की जय। जय जय गणेशा।